बटुकभैरवस्तोत्रम्। अस्य श्री बटुकभैरव नामाष्टशतकस्य आपदुद्धारणस्तोत्रमन्त्रस्य बृहदारण्यको नाम ऋषिः, श्रीबटुकभैरवो देवता, अनुष्टुप्छन्दः, ह्रीं बीजं, बटुकायेति शक्तिः, प्रणवः कीलकम्, अभीष्टसिद्ध्यर्थे जपे पाठे विनियोगः। ॐ ह्रीं ह्रौं नमः शिवाय। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसांसि खर्पराशि स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कङ्कालः कामशमनः कालकाष्ठातनुकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभावान् नागहारो नागपासो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसांसि खर्पराशि स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कङ्कालः कामशमनः कालकाष्ठातनुकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभावान् नागहारो नागपासो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिशश्च। ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वसकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपासो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वसकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपासो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनीवशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपासो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनीवशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः। कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपोयोगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपासो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनीवशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपोयोगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपासो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनीवशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसांसि खर्पराशि स्मरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कामशमनः कालकाष्ठातनुकविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुभैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभावान्। नागहारो नागपाशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनोज्ज्वलन्नेत्र त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधिशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः शोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनीवशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। ॐ नमः शिवाय। ॐ श्री बटुक भैरवार्पणमस्तु। ॐ श्री बटुक भैरव देवाय नमः।